अहं हि सर्वयज्ञानाम् भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातश्च्यवन्ति ते अहं हि सर्वयज्ञानां भोक्ता च प्रभुहु एव च न तु माम अभिजानन्ति तत्वेन अतः शिवन्ति ते अहम् हि सर्वयज्ञानाम् अहम् हि सर्वयज्ञा च प्रभुरेव च भोक्ता च प्रभुरेव च न तु मामभिजानन्ति न तु मामभिजानन्ति तत्त्वेनातश्च वन्ति ते तत्त्वेनातश्च वन्ति ते अहंसि सर्वज्ञानाम् भोक्ता च प्रभुरेव च अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनात्यश्च वन्ति ते न तु मामभिजानन्ति तत्त्वेनातश्च वन्ति ते अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातश्च वन्ति ते अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातश्च ते